यः संवेद स वेदविद अतश्चोल्पं प्रसृता तस्य शाकाः गुणाः प्रगृहाविषयप्रवादा अतश्च मूलान्यनुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके न ततः पदं तत् परिमार्गितव्यं यस्मिन् गता न निवर्तन्ति भूयः जातं पुरुषं प्रपद्ये यः प्रवृत्ति क्ता सुखदुःखसन्ने दर्शन्त्यमूढा परमं व्ययम् तत् तदर्भासयते सूर्यः न शशाम्बो न पावकः न निवर्तन्ते तद्धाम परमं मम ममैवांशो जीवलोके जीवभूतः सनातनः ृदिस्थानि कर्षति शरीरं यदवाप्नोति यदा दुर्ग्रामतीश्वरः गृहे पैतानि संयाति वायुर्गन्धानि वाशयात् श्रोत्रं चक्षुस्पर्शनं च रसनं प्राणमेव च अधिष्ठायमनश्चायं विषयानुपसेवते वापि पुनं वा गुणान्वितं विनानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषः यटन्तो योगिनश्चैनं पश्यन्त्यात्मन्यवस्थितं यटन्तोऽप्यकृतात्मानः नैनं पश्यन्त्यजेतसः गतं तेजः जगद्भासयते जिलं यच्चन्द्रमसि यच्चाग्नौ तेजो विद्धिमामतं कामामिश्यचभूतानि कारयाम्यहमोयसा कृष्णामि चौषधि सर्वाः सोमो भो द्वारसात्मकः प्राणिनां देहमाश्रितः प्राणापानसमायुक्तः पचान्यन्नं च दुर्विधं सर्वस्य चाहं हृदिसन्निविष्टः मद्धस्मृतिर्नायमपोहनञ्च ना वेदैश्च सर्वैरहमेव वेद्यः वेदान्तकृद्वेदविदेव चाहम् स्वाविमौ पुरुषौ लोके क्षरश्चाक्षर एव च क्षरः सर्वाणि भूतानि उच्यते उत्तमपुरुषस्वन्यः परमान्येत्युदाहृतः पुरुषोत्तमः यो मामेव सम्पूर्णः ज्ञाना पुरुषोत्तमं स सर्वविभजरि मां सर्वभावेन भारत इति गुह्यतमं शास्त्रम् इदमुक्तम् मया नेतद्बुद्ध्वा बुद्धिमान् ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसम्पादे पुरुषोत्तमयोगो नाम